सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सन्तोषस्य प्राप्तिः। पूर्वं कश्चन धनिकः आसीत्। अपारम् ऐश्वर्यम् आसीत् तस्य। गृहे पत्नी पुत्रादयः सन्ति, सेवकाः सन्ति, भोगसाधनानि सन्ति, सर्वविधानि आनुकूल्यानि अपि सन्ति। किन्तु तस्य जीवने अभावः तु सन्तोषस्य। सन्तोषप्राप्त्यर्थं यद्यत् कर्तुं शक्यं तत् सर्वम् अकरोत् सः। तथापि सन्तोषः तु न प्राप्तः। अन्ते कश्चित् अवदत्, अस्मन्नगरं प्रति कश्चन सन्यासी आगतः अस्ति। तस्य मार्गदर्शनं भवान् प्राप्नोतु इति। एतत् अङ्गीकृत्य धनिकः तं सन्यासिनं गृहं प्रति निमन्त्रितवान्। सन्यासी धनिकेन कथितं श्रुत्वा अवदत्, भवतः ऐश्वर्यं द्रष्टुम् इच्छामि आदौ। सर्वं वस्त्रेण बद्धा आनय इति। तदनुगुणं धनिकः कपाटिकास्थानि आभरणसुवर्णनाणकादीनि सर्वाणि वस्त्रेण बद्धा सन्यासिनः पुरतः स्थापितवान्। सन्यासी बन्धनम् अपनीय सर्वं सकृत् दृष्ट्वा पुनः वस्त्रबन्धनं विधाय तं बन्धम् उन्नीय ततः वेगेन पलायनम् आरब्धवान्। ऐश्वर्यं स्वीकृत्य पलायमानं सन्यासिनं दृष्ट्वा धनिकः क्षणं यावत् दिग्भ्रान्तः। सः झटिति, भोः कपटसन्यासिन्, तिष्ठ तिष्ठ इति उच्चैः आक्रोशन् तम् अनुसृतवान्। सन्यासी वेगेन अधावत्। धनिकः महता कष्टेन तम् अन्वधावत्। मुख्यमार्गेण, लघुमार्गेण, उपमार्गेण च धावन् सन्यासी अन्ते धनिकस्य गृहमेव प्राप्नोत्। तम् अनुसरन् धनिकः अचिरात् एव तत्र आगतः। गृहं प्राप्तवते धनिकाय धनग्रन्थिं प्रत्यर्प्य, भोः प्रतिस्वीकुरु एतत्, किं तव ऐश्वर्येण मम इति अवदत् सन्यासी। धनिकः झटिति वस्त्रग्रन्थिम् अपनीय परिशीलितवान्, सर्वाणि सन्ति वा न वा इति। सर्वाणि यथापूर्वम् आसन् तत्रैव। एतस्मात् धनिकस्य मुखं सन्तोषेण विकसितं जातम्। तदा सन्यासी अवदत्, अयि भोः, एतानि आभरणादीनि इतः पूर्वमपि तव समीपे आसन्। इदानीमपि तानि त्वत्समीपे सन्ति। वैशिष्ट्यं नाम पूर्वं यः न आसीत् सः सन्तोषः इदानीमस्ति त्वयि। सन्तोषः अस्मासु एव तिष्ठति, न तु धनादिषु। धनसङ्ग्रहणमात्रेण तु सन्तोषः कदापि न भवति। अतः धनं वितर, दीनानां सेवां कुरु, परोपकारं चिन्तय, तस्मात् त्वया अपारः सन्तोषः प्राप्स्यते इति। तस्मात् दिनात् धनिकः सम्पत्तेः वितरणम् आरब्धवान्। ततः तस्य सन्तोषः दिने दिने अवर्धत।